panels that we have on the walls leading inside the Dhyana Linga, portraying the Shiva Bhakts. The Union Minister will now offer the Linga Jyoti to Dhyana Linga. This is a unique lamp that combines the elements of water and fire and has been designed by Sadhguru to be offered to Dhyana Linga as a symbol of purification and light. Sri Amit Shah adorning himself with the black shawl that is usually worn as you enter Dhyana Linga. With the Linga Jyoti that will be offered to Dhyana Linga. You can already see our guests seated inside, waiting for the Panchabhuta Kriya to begin. Going in procession around the Dhyana Linga to place the lamp in front. Sri Amit Shah making an offering of the Panchabhutas or the 5 elements and flowers to Dhyana Linga. The Tamara once again, the lotus flower. The Panchabhuta Kriya invoking a certain aspect of Shiva known as Bhuteshwara or the master of elements. समर्पयामि श्री गुरु चरण कमलेभ्यो नमः आचमनीयं समर्पयामि श्री गुरु चरण कमलेभ्यो नमः पुष्पांजलि गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्मा तस्मै श्री गुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्
एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। पुष्पाञ्जलिं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। संसारसमुद्रताय नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावामुदमालिकाभ्यां दूरीकृतानं रविपद्धतेभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययो श्रीत्वपितां समीं कदाचिदप्याशु दरिद्रवर्यां मूकाश्च वाचस्पतितामृताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकणिकाशपदायलाभ्यां नानाविमोहादिनिवारिकाभ्यां नमजनाभीष्टततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नृपालिमौलिवज्ररत्नकान्ति सरिद्विराजचषकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्तकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्यापि संशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवाङ्ग्रे स्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाचापराणामखिलेष्टताभ्यां स्वाहा सहाय चतुरन्दराभ्यां स्वान्ता च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रताय नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावाम्बुधमालिकाभ्यां दूरीकृतानं रविपद्धतेभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययो श्रीपतितां समीं कदाचिदप्याशु दरिद्रवर्यां मूकाश्च वाचस्पतितामृताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकणिका
एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेत्या वनस्पति क्षमया दर्धस्योजसा यद्देयाभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेत्या वनस्पति क्षमया दर्धस्योजसा यद्देयाग्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेत्या वनस्पति क्षमया दर्धस्योजसा यद्देयाभ्रस्य विद्युतो दिवो वर्षन्ति वर्षयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेत्या वनस्पति क्षमया दर्धस्योजसा यद्देयाभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः एतदेशप्रसूतस्य सकाशादाग्रजन्मनः स्वं स्वं चरित्रं शेक्षरे पृथ्व्यां सर्वमानवाः दुर्भाचेत्या वनस्पति क्षमया दर्धस्योजसा यद्देयाभ्रस्य विद्युतो दिवो वर्षन्ति वर्ष्टयः अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नादहि तमांसा सृजवर्चसा अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वानग्नागहि तमांसा सृजवर्चसा अन्नाद्भवन्ति भूतानि पर्जन्यधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः
अग्निदूतं वृणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् अग्निदूतं वृणीमहे होतरं विश्ववेदसं अस्य यज्ञस्य सुक्रतुम् अग्निमग्निमवीमभिः सदा हवन्त विश्वतिम् अव्यवाहं पुरुप्रियम् यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामिते मध्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्युद्वता यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामिते मध्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्युद्वता यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामिते मध्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्युद्वता यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्व आश्रमाः वायो शुक्रो आयामिते मध्वो अग्रं दिविष्टिषु आयाहि सोमपीडये स्वार्हो देव्युद्वता हे अमृतं
विभृतो ये हविंषि ये श्रुत्या विभृतो ये मनुष्या हे अमृतं विभृतो ये हविंषि ये श्रुत्या विभृतो ये मनुष्या ध्यावत् पृथिवी भवतं ये श्रोणे ध्यावत् पृथिवी भवतं ये श्रोणे तेनो मुञ्चतमां वासाः नमस्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे नमस्तुत्याद्यावत् पृथिवीभ्यामन्तरिक्षं युध्यावे हवींषि सूरीश्वरा हवींषि सूरीश्वरा भूमिमङ्गलम् भूमिमङ्गलम् उदगमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् जगतमङ्गलम् देहमङ्गलम् देहमङ्गलम् मनोमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् आत्ममङ्गलम् भूमिमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् देहमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 भूमिमङ्गलम् भूमिमङ्गलम् उदगमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् जगतमङ्गलम् देहमङ्गलम् देहमङ्गलम् मनोमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् आत्ममङ्गलम् भूमिमङ्गलम् उदगमङ्गलम् अग्निमङ्गलम् वायुमङ्गलम् गगनमङ्गलम् सूर्यमङ्गलम् चन्द्रमङ्गलम् जीवमङ्गलम् जगतमङ्गलम् देहमङ्गलम् मनोमङ्गलम् आत्ममङ्गलम् सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 सर्वमङ्गलम् भवतु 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 मनोबुद्ध्यहङ्कारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायु चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातुर्न वा पञ्चकोश